श्रीवराहसहस्रनामस्तोत्रम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। शङ्कर उवाच। यः पूजयेत् परमात्मानं श्रीमुष्णेशं महाप्रभुम् वराहस्य सहस्रेण नाम्नां पुष्पसहस्रकैः हतकण्टकसाम्राज्यं लभते नात्र संशयः। पार्वत्युवाच। किं तन्नाम सहस्रं मे येन साम्राज्यमाप्नुयात्। ब्रूहि शङ्कर तत्प्रीत्या वराहस्य महात्मनः। श्रुत्वा वराहमाहात्म्यं न तृप्तिर्जायते क्वचित्। को नु तृप्त्येत तनुभृत् गुणसारविदां।